श्रीमातः श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी श्रीचक्रराजनिलये सुप्रभातं भवानि ते। श्रीमातः श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी श्रीचक्रराजनिलये सुप्रभातं भवानि ते। उत्तिष्ठ जगतां मातः पूर्वा सन्ध्या प्रवर्तते भुवनावनकार्याय सुप्रभातं भवानि ते। उत्तिष्ठ जगतां मातः पूर्वा सन्ध्या प्रवर्तते भुवनावनकार्याय सुप्रभातं भवानि ते। तव सुप्रभातमज विष्णुवर्णिते।